परिचिलो आरवे मिगजालनागिदम् एकमभ्यसन निर्भरोदशरे तत्परापसुखकल्पिकोत्सवाः मुक्तभक्तकुलमौलिताङ्गदाः सञ्चरेम सुखनारदाधिपते समाधिविजये जयं पुनः मञ्चुमोटरसिलक्रमेण वा योगवस्य मनिलं षडाश्रयैः उन्नयत्यदुषुम्नयासनैः लिङ्गदेहमपि सत्यजन्मतो लीयते कैवले निराग्रहः उज्ज्वलोककुतकीर्तिमूर्धतः शान्तमेव कर्णैः लीयते अग्निवासरवलक्षपक्षगैः उत्तरायणजुषासदैवतैः प्रापिदोरविपदं भवत्परो मोदवान् ध्रुवपदान्दमीयते आदिगौतमहरालये यथा शेषवक्त्रदहनोष्मणाभ्यते ईयते भवतु भासयस्तदा वेदसः परमतः पुरैभवा क्रमादमपदेदवामचन्ने प्राणदक्षययेति मुक्तदा चेचया खलु पुराभिमुच्यते संविविद्य जगदण्डमोजसा तस्य दक्षिणवयो महोनिलज्जो महत्प्रभृतिसत्सखाकृतिः तत्तदात्मकतया विशंसुखी याते परमनाथं विभो अच्चिरादिगणे मेरे संविजन्ने विच्चिदं न भजते जगत्पदे सच्चिदात्मकमपल्गुणोदयाने उच्चरन्तमनिलेश पाहि माम् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द यथा विक्रमनिगमनेन्द्रियमवदे प्राप्राकृतप्रत्यये मायायां वनसाम्यरुद्धविगतो दर्या कदायालयं नो मृत्युं च कदामिदं च समबोधे नानो नराकेशिलये तत्रैकस्तमशिष्यदाभिः परानन्दप्रकाशात्मना कर्मगुणान् च जीवनिवहः विश्वं च कार्यं विभो चिल्लीलारतिमे श्रीत्वय्यदा निर्लीन धामाययोः तेषां नैव पतङ्गसत्त्वमयिवोः शब्दात्मना तिष्ठता नो चेत् किं गगनप्रचोलसदृशां भूयो भवेत् सम्भवः एवं च दिवराजकालमिददा वीचांसि शर्षात्मिका बिभ्राणे जयजुष्टुवे भुवने वाहाय माय